जननी जन्मभूमिश्च जाह्नवी च जनार्दनः। जनकः पञ्चमश्चैव जकारा पञ्चदुर्लभाः। मामनो मधुपो मेघो मर्कटो मद्यपो मरुत्। मक्षिका मत्कुणो मत्स्यो मकारादश चञ्चलाः। भारतं पञ्चमो वेदः सुपुत्रः सप्तमरसः। दाता पञ्चदशं रत्नं जामाता दशमो ग्रहः। पुण्यस्य फलमिच्छन्ति पुण्यं मानवाः। फलं पापस्य नेच्छन्ति पापं कुर्वन्ति नित्यशः। 18 पुराणेषु व्यासस्य वचनद्वयं। परोपकारपुण्याय पापाय परपीडनं। गते शोको न कर्तव्यो भविष्यन्नैव चिन्तयेत्। वर्तमानेन कालेन वर्तयन्ति विचक्षणाः। वृथा वृष्टिः समुद्रेषु वृथा तु तस्य भोजनं। वृथा दानं समर्थस्य वृथा दीपो दिवापि च। चन्दनं शीतलं लोके चन्दनादपि चन्द्रमाः। चन्द्रचन्दनयोर्मध्ये शीतला साधु सङ्गतिः। गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा। पापं तापं च दैन्यं च घ्नन्ति सन्तो महायशः। नरस्याभरणं रूपं रूपस्याभरणं गुणः। गुणस्याभरणं ज्ञानं ज्ञानस्याभरणं क्षमा। Thanks for watching this video.